पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ति कीलं भवनकलहं सानगति अतस्तेषां शिक्षां शुभगमणिमञ्जीरणितः चलादाक्षक्षाणम् चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपटः प्रच्छदपटः त्वदीयानां भासा प्रतिपर्णरागारुणतया शरीरी शृङ्गारो रस इव दृशां दुग्धिकुटुकम् अरालाकेशेषु प्रकृतिसरलामन्दहसिते शिरीषाबाचित्ते दृशदुपलशोभा कुचतटे वृषं तन्वी मध्ये ऋतुरुरसिजारोगविषये जगत्रात्वं शम्भो जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं वृत्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानां असुलभा तदा ह्येते निहिताः शतमकमुखा सिद्धिमतुला तव द्वारोपान्तस्थितिभिर्हणिमाध्याभिरमराः कलन्त्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्याम् आसङ्गः पुरवकतरो अप्यसुलभः गिरामाहुर्देवी न गृहिणीमागमविधो हरे पत्नी पद्मा हरसहचरीमद्वितनया तुरीया कापि त्वं दुरदिगमनिसीममहिमा महामाया विश्वम् यसि परब्रह्ममहिषि कदा काली मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णे जनजलो प्रकृत्या मूकानामपि च
कवितारणतया कदा धत्ते वाणी मुखकमल तांबूल रसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्निव क्षपितपशुपा श्रव्यतिकर परानन्दाभिख्यं रचयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरणीयजनविधिः सुदासोऽथे चन्द्रोपलजललवैर्हर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाभिस्तव जननी वाचा स्तुतिविजम्।